समर्पयामि विघ्नराजाय नमः सर्वांगनं भोजं समर्पयामि रेखदिशांत भोजं समर्पयामि सुमकाय नमः माजीपत्रं भोजं समर्पयामि देवो देवो ఎవరో అంటే పైత్రి విఘ్నేశ్వరుడి మీద ఒక్కొక్క పైత్రి పూజ చేయాలి. ఓం సుమకాయ నమః మాచీపత్రం భోజం సమర్పయామి ओम देवताभ्यो सोमकाय नमः माचीपत्रं भोजं समर्पयामि गणाधिपतये नमः बृहस्पतिपत्रं भोजं समर्पयामि उमापुत्राय नमः बिल्वपत्रभोजं करिष्यामि गजाननाय नमः दूर्वांगनं भोजं समर्पयामि ओम हरासुनाय नमः ओम दत्तात्रेयपत्रं भोजं समर्पयामि लंबोदराय नमः बद्रीपत्रं भोजं समर्पयामि गृह गजाननाय नमः अपमार्गपत्रं भोजं समर्पयामि गजकर्णाय नमः तुलसीपत्रं भोजं समर्पयामि एकदन्ताय नमः सूचीपत्रं भोजं समर्पयामि विकटाय नमः करवेलपत्रं भोजं समर्पयामि भिन्नदन्ताय नमः विष्णुकान्तपत्रं भोजं समर्पयामि मटनाय नमः दाळिमापत्रं भोजं समर्पयामि देवता सर्वेश्वराय नमः देवदारपत्रं भोजं समर्पयामि पालचन्द्राय नमः मरुवाकपत्रं भोजं समर्पयामि हेरम्भाय नमः सिंधुवारपत्रं भोजं समर्पयामि स्वल्पकर्णाय नमः जाजीपत्रं भोजं समर्पयामि सुरा गजाननाय नमः ओम कनिकंकपत्रं भोजं समर्पयामि भक्ताय नमः समीपत्र पूजां समर्पयामि विनायकाय नमः भक्ताय नमः समीपत्रं भोजं समर्पयामि विनायकाय नमः अस्मिता पत्रं भोजं समर्पयामि सुरसेविताय नमः